गणेशपुराणम् उपासनाखण्ड चतुरशीतितमोऽध्यायः। शङ्करस्य समीपं कामदेवस्य भस्मीभवनम्। क उवाच एवमुक्त्वा गतः कामः सुरकार्यार्थसिद्धये अपश्यच्छङ्करं स्थानं वृक्षवल्लीसमाकुलम्। सिंहशार्दूलजुष्टं च पक्षिष्वापदसंयुतं स्वयं च निर्ममे माया वाटिकां तत्क्षणेन सह। सरोवराणि भूरीणि सुधारूपजलानि च अनेककुसुमान् वृक्षा नागव्यूतिसुगन्धिभिः। जम्बाम्रबदरीवृक्षान् सुपक्वफलशालिनः तथैव रम्भापणसा नारिकेली सखर्जुरीः। एलालवङ्गमारीच वृक्षानन्याननेकशः अगृह्यमाणो गन्धोऽसौ हरणासापुरं यया। उषःकाले हरोपश्य ज्योत्स्नाजलयं मनोहरम् अनेकफलपुष्पाढ्यं कामकाननमद्भुतम्। तदैव भेदयामास मानसं शूलिनस्तु सः स्वीयमशोकवणिकां दिक्चके मनसा शिवः। देहभावं गतो देवश्चिन्तयामास कारणम् कृतं केन तपोविघ्नं कृतमेतद्वनं शुभम्। अकस्मात् रचितं केन दुष्टेनेदं गतायुषा आबध्य भ्रुकुटीं रोषात् आरक्तनयनोदरः। कामस्तु भयसन्त्रस्तो लीनः क्वापि न गृह्यते इन्द्रादीनां ससस्मार स्मृतास्तेनात्र ते ययुः। विमानानि समारूढाः कार्यसिद्धीच्छयासुराः शिवेन ददृशे तावन्मदनोऽते लघुकृशः। उद्घाटयं तृतीयं स नेत्रं दग्धं मनोभवम् चकम्पे पृथिवी सर्वा स्वर्गपातालमेव च। माजयीति ब्रुवन्देवा यावत्तावत् स नेत्रजः चकार भस्मसात्कामं भस्ममात्रावशेषितम्। ततो भिल्ली महेशानं प्रार्थयामास सादरम् नमस्कृत्वाञ्जलिं बद्ध्वा त्रैलोक्यहितकाम्यया। त्रैलोक्यदाहकं वह्निम् उपसंहर शङ्कर ब्रह्मलब्धवरो दैत्यस्तारकोऽति महाबली। आक्रान्तं तेन त्रैलोक्यं निस्वाध्यायं निराहुति। स्थानच्युतासुरा सर्वे त्वां दृष्ट्वा तपसि स्थितम्। त्वरया काममामन्त्र्य देहभावाय ते नघ अप्रेषयन् स वै भस्म जातश्रेष्ठापराधतः। इदानीं देवरक्षास्मां त्वामेव शरणं गतान् विख्यातस्त्रिषु लोकेषु शरणागतपालकः। क्षमस्व कृपणानां त्वं देवानां शरणैषिणाम्
अपराधं महादेव करुणाकर शङ्कर कवच इति तस्य वच श्रुत्वा स्वङ्घ्रिस्थशिरसो मुनिं जगादहास्यवदनो वह्निं संहृत्य शङ्करः उत्तिष्ठोत्तिष्ठ देवानां रक्षणं कृतमद्य मे पादयोपतीतायास्ते वचसा प्रणयेन च तत आलिङ्ग्य सहसा भिल्लीमं कमथानयत् वृषभारुह्य च तया सार्धं कैलासमागमात् वृषभारुह्य च तया सार्धं कैलासमागमात् इति श्रीगणेशपुराण उपासनाखण्डे कामदहनं नाम 84तमोऽध्यायः।